ओं नमस्ते रुद्रमन्यभवदोदशभे नमः नमस्ते तदन्वने बाहुभ्यामुदते नमः यादैषज्युतमाशिवं बभूवते धनः शिवाद्रव्याया तपतया नो रुद्रं मृडया याते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तुर्वासन्तमयाग्रसन्ताभिजागसी यामिशिङ्ग्रसन्तहस्तेवभर्त्यस्तवेनायनव्याधनीनां पतये नमो नमः कुकुभाजनशङ्किने स्तेनानां पतये नमो नमो निशङ्किरेषुमधे तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्थायूनां पतये नमो नमो निजैरवे परिचराचारण्यानां पतये नमो नमस्त्रकाभिभ्यो जिघागुं सत्योमुस्तदां पतये नमो नमो शिमद्भ्यो नाक्तञ्जरद्भ्यप्रगृन्तानां पतये नमो नमो हृद्धाय च वामनाय च नमो बृहते च परिशीयते च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः च वेदाधराय च नमः शीघ्रियाय च शीभ्याय च नमो ऊर्व्याय च वत्पन्याय च नमः त्रोदत्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय च अपगल्भाय च नमो जघन्याय च बुद्धियाय च नमस्तोभ्याय च प्रजसर्याय च नमो याम्याय च क्षेम्याय च नमो उर्वृत्याय च कल्याय च नमस्तलोक्याय च अवसान्याय च नमो मन्याय च कक्ष्याय च नमद्रवाय च प्रतिद्रवाय च अन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च भर्त्याय च नमो मेघ्याय च विद्युत्याय च नम ईध्रयाय च तप्याय च नमो वात्याय च रेष्म्याय च नमो वास्तव्याय च वास्तुपाय नमातार्याय च लाद्याय च नमश्चित्याय च फेन्याय च नमस्ते गत्याय च प्रवाक्याय च नम हिरण्याय च प्रपद्याय च नमः किगुंशलाय च क्षयनाय च नमः कवर्धने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमश्चङ्गाय च पशुपतये च नम उग्राय च भीमाय च नमो अग्रे वधाय च दूरे वधाय च नमो हन्त्रे च हनीयजे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमश्चम्भवे च कामश्च मे सोमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणञ्च मे यन्ताच मे धर्ताच मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञात्रञ्च मे सूश्च मे प्रसूश्च मे क्षीरञ्च मे लयश्च महार्तञ्च मे अमृतञ्च मे यज्ञञ्च मे नामयश्च मे देवातुश्च मे दीर्घायुत्वञ्च मे मित्रञ्च मे भयञ्च मे सुगञ्च मे शयनञ्च मे सूषाच मे सुदिनञ्च मे ऊर्च मे सुनृताच मे पयश्च मे रथश्च मे घृतञ्च मे मधुच मे सद्धिश्च मे तपीतिश्च मे कृषिश्च मे वृक्षिश्च मे जैत्रञ्च मा औद्ध पार्वती पतये हर हर महादेव।